गुरुभ्यो नमः। श्री दक्षिणामूर्ति पंचरत्नस्तवम्। मत्तरोगशिरोपरिस्थितनृत्यमानपदाम्बुजं भक्तचिन्तितसिद्धिकालविचक्षणं कमलेक्षणं भुक्तिमुक्तिफलप्रदं भुवि पद्मजाच्युतपूजितं दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। वित्तदप्रियमर्चितं कृतकृशातीव्रतपोव्रतैः मुक्तिकामिभिराश्रितैः मुहुर्मुनिभिर्दृढमानसैः मुक्तिदं निजपादपङ्कजसक्तमानसयोगिनां दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। कृतदक्षमखाधिपं वरवीरभद्रगणेन वै यक्षराक्षसमर्त्यकिन्नरदेवपन्नगवन्दितं रत्नभुग्गणनाथभृद्भ्रमरार्चिताङ्घ्रिसरोरुहं दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। नक्तनादकलाधरं नगजापयोधरमण्डलं लिप्तचन्दनपङ्ककुङ्कुममुद्रितामलविग्रहं शक्तिमन्तमशेषसृष्टिविधानके सकलं प्रभुं दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। रक्तनीरजतुल्यपादपयोजसन्मणिनूपुरं बन्धनत्रयभेदपेशलपङ्कजाक्षशिलीमुखं हेमशैलशरासनं पृथुसिञ्जनीकृतदक्षकं दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। यः पठेच्छ दिने दिने स्तव पञ्चरत्नमुमापतेः पुरातले मया कृतं निखिलागममूलमहानलं तस्य पुत्रकलत्रमित्रधनानि सन्तु कृपाबलात् ते महेश्वर शङ्कराखिलविश्वनायक शाश्वत। इति अगस्त्यकृत श्री दक्षिणामूर्ति पंचरत्नस्तवं सम्पूर्णं शुभम्।